क्षीरसिन्धुसुतां देवीं कोट्यादित्यसमप्रभां हिरण्मयीं नमस्यामि। लक्ष्मीं मन्मातरं श्रियं वरदां धनदां नन्द्यां प्रकाशसत्कनकस्रजां हिरण्मयीं नमस्यामि। लक्ष्मीं मन्मातरं श्रियं आद्यन्तरहितां नित्यां श्रीहरेरुरसि स्थितां हिरण्मयीं नमस्यामि। लक्ष्मीं मन्मातरं श्रियं पद्मासनसमासीनां पद्मनाभसधर्मिणीं हिरण्मयीं नमस्यामि। लक्ष्मीं मन्मातरं श्रियं देवी दानवगन्धर्वसेवितां सेवकाश्रयां हिरण्मयीं नमस्यामि। लक्ष्मीं मन्मातरं श्रियं हिरण्मय्यानुदिं नित्यं य पठत्यतयत्नता प्राप्नोति प्रबुधां प्रीतिं धनं मानं जनो ध्रुवम्।